हरि ओम नमस्कार सुप्रभातम नमस्कार महोदय सुप्रभातम अद्य वयम नूतनं पाठं पठामः अस्तु महोदय पठामः मम नाम उदयः अहं शिक्षकः अहं अध्यापकः मम नाम राजेन्द्रः अहं छात्रः अहं सैनिकः भवान् कः अहं वैद्यः अहं देशभक्तः भवान् कः अहं सैनिकः भवान् कः अहं आरक्षकः समीचीनम् भवती का अहं छात्रा भवान् कः अहं बालकः भवती का अहं गायिका अहं नर्तकी उत्तमं ज्ञातवन्तः किल अहं भवान् भवती उत्तमं ज्ञातवन्तः किल अद्यतनपाठः अहं भवान् भवती नमस्ते अहं आलोकः भवान् कः अहं उदयः हे भवान् कः अहं गायकः नमस्ते भवती का अहं लेखिका भवती का अहं शिक्षिका हरि ओम तिष्ठतु तिष्ठतु भवती का अहं अधिकारिणी भवान् कः अहं उद्योगी अस्तु राम राम पुनः मिलामः अस्तु राम राम पुनः मिलामः